कावेरीतीरवासाय कारुण्यामृतवर्षिणे रामब्रह्मतनूजाय त्यागराजाय ते नमः। रामकृष्णयति श्रेष्ठशिष्याय गुरुमूर्तये रामचन्द्रसुभक्ताय त्यागराजाय ते नमः। कमलापुरवास श्रीत्यागराजकृपात्मने वेदशास्त्रप्रवीणाय त्यागराजाय ते नमः। नादामृतरसानन्द भक्तचित्ताय योगिने रामरत्नप्रकाशाय त्यागराजाय ते नमः। इह भोगविरक्ताय रामार्चनरताय च तिरुवाडी निवासाय त्यागराजाय ते नमः। पञ्चनदपुरीवास परमेश पदार्चने चित्ताय गुरुभक्ताय त्यागराजाय ते नमः। षण्णवति महाकोटि राममन्त्रजपात्मने रामसेवान्तरङ्गाय त्यागराजाय ते नमः। रामास्थानकवीसाय रामराज्यप्रभाविने आनन्दरसपूर्णाय त्यागराजाय ते नमः। वाल्मीकिसुखप्रह्लाद नारदांसज सद्गुरोः रामपादाब्जभृङ्गाय त्यागराजाय ते नमः। स्वरार्णवसमुद्भूत स्वररत्नप्रकाशिने सङ्गीतशास्त्रबोधाय त्यागराजाय ते नमः। सर्वसङ्गपरित्याग सन्न्यासाश्रमधारिणे अद्वैतामृततत्त्वाय त्यागराजाय ते नमः। त्यागराजाय ते नमः। त्यागराजाय ते नमः।